सांद्रानंदावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगम शतसहस्रेण निर्भास्यमानं अस्पष्टं दृष्टमात्रे पुरुरु पुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानां हन्तभाग्यं जनानां हन्तभाग्यं जनानां हन्तभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरस्थैः अनभ्यर्थिदानभ्यर्थन् कामानजस्रं वितरति परमानन्द सान्द्रा गतिं च नम्राणां सन्निधत्ते सततमपि पुरस्थैः अनभ्यर्थिदानभ्यर्थन् कामानजस्रं वितरति परमानन्द सान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकबल पारिजातो हरेत्त्वं क्षुद्रं तं चक्रवाणीद्रुमं अभिलषति व्यर्थमर्थि व्रजो शेषलभ्यो निरवधिकफल पारिजातो हरे त्वं क्षुद्रं तं चक्रवाणीद्रुमं अभिलषति व्यर्थमर्थि व्रजो अग्रे पश्यामि तेजो निबिडतरगणा यावलीलोभनीयं पीयूषप्लवितोऽहं तदनु तदुदरे दिव्यगैशोरवेषम् तारुण्यारम्भरम्यं तारुण्यारम्भरम्यं परमसुखरसास्वाद रोमाञ्चिताङ्गे रावीदं नारदाद्दैर्विलसदुपनिषत् सुन्दरी मण्डलैश्च साक्षात्परं ब्रह्म तस्मै श्री गुरवे नमः सच्चिदानन्दरूपाय विश्व सत्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः यं प्रज्ञचन्द्रमनपे समपे सकृत्यं देवायिनो विरहगातयाजुवावम् पुत्रेति तन्मतया तरवो विनेदो तन्सर्वबोधया मुनिनानि तोऽस्मि ॐ सर्वशिवगानमसर्वदुभ्यो नमस्ते सर्वयोगासर्वशान्त वैश्यस्य तुभ्यं नमः ॐ भोजिष्योगानमनं सर्वशान्तं कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय श्रीकृष्णाय वयं नमः नश्यं नश्यं दयं कंसचारोणमर्दनं
देवके परमानंदम कृष्णं वंदे जगद्गुरुं ओं सर्वदेशानां सर्वशान्तस्य योगदायनस्य विश्वं दिव्यं नमः ओं भोजस्य योगाय नमो वनस्पतिदानं पुष्पस्य योगाय नमो ओं पुष्पस्य योगाय नमो सोम समर्गस्य विश्रामस्य चन्द्रस्य समर्पयामि चन्द्रस्य ओं गन्धं समर्पयामि ओं गन्धस्वामि दत्तं दक्षप्रदे हे प्रसिद्ध सिद्धिसा नमो नमस्ते सर्वज्ञं नमस्ते योगं नमः गन्धं समर्पयामि ओं गन्धस्य योगाय तुभ्यं नमः सर्वशान्तं तुभ्यस्य योगाय नमो गन्धस्य तुभ्यश्राय नमस्ते नमः ओं भगवान् विश्वेश्वरभ्यो नमो नमस्ते नमो नमस्ते सर्वविष्णुभ्यो योगाय सर्वदान्तं भोजस्य योगं जलस्य नमो नमस्ते सदान्तो योगाय नमो नमस्ते सर्वदुभ्याय देशयोगाय नमः सर्वदुभ्यस्य देशयोगं नमस्ते योगं नमः ओं सहस्रशेखाभृगः सहस्राक्षसहस्रपादान् शमो विघ्नं सर्वैर्भूतं दक्षावाप्यं मा मुदामृतशानजनन्येनाद्रहदे एता वाणिज्यमे माताज्यायांस्य भूर्भुवः पादोषेहा भवत्पुनः तदा विघ्नन्द्रामशानशनानशने हवि तदा विराजादिविराजाधिपार्हः प्रोक्षन् पुरुखं जातमकृतः तेन देवा मुखं किमस्यासीत् किं भावात् ब्रह्मलोचे मुखमासीत् भावात् पदव्यां श्रोत्रा अजायत श्रोत्रा वाशुक्रारस्य मुखाजायत इदकुं हविः प्रजनम्ये असरसवीडग्ं सर्वसरग्ं सस्ताय आत्मशनिपरजा शनिला शनिः विनां बहुलां परो तन्नं पयोस्मा शिवदत्ता ॐ सर्वस्य योगं नमो नमस्ते सर्वतोभ्यं योगाय सर्वशान्तं नमः ॐ मोकं करोति वाचालं मङ्गल्यं विष्टेवहि यदि कृपालमहं वन्दे परमानन्दमाधवं सर्वे भवन्तु सुखिना सर्वे चन्द्र निरामया सर्वे भद्राणि पश्यन्तो मा कश्यन्तु विभ्राणये ॐ शान्ते शान्ते शान्तिः ॐ विष्णु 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 तद्यापराधे श्रीशरद्वाराकल्पे जम्बुद्वीपे भारतवर्षे भारतखण्डे आर्यावैकदेशान्तर्गते केरलाजनपदे नगरीपुरक्षेत्रं श्रीमहाविष्णुक्षेत्रे कलाम्बरधरं विष्णुं शशिवन्दं खदर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशमये श्रीगुरुवायूरप्पाशरणम् दशकं 23 भगवान्ते मधुरयात्र निशमय्यतवादयानवर्तां
विषमार्तक पशुपाल बालिकास्ताः किमिदं किमिदं कथं नु धीमाः समवेदा परिरेविरान्यकुर्वन् करुणानिधिरेशनन्दसूनुः कथमस्मान् विसृजेदनन्यनादः वदन किमु दैवमेवमासीद् इति तास्त्वदमानसविलेवुः चरमप्रकरे प्रदिष्टमानः सखपित्रानिधिमित्रमण्डलैश्च परितापवरं निदं विनीनां शमहिषन्दमनुसखाय मेघम् अधिरादुभयामि सन्निधं वो बविदा साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमन्दिष्ये दृढमित्वाश्वसिधावधूरकाशिः सविषादवरं स याचमुच्चैः अधिदूरं वनिदा विरीक्षमाणः मृदुदत्तिचिपादयन्नपाङ्गान् सबलो क्रूररथेन निर्घतो भुः अनसा बकुलेन वल्लवानां मनसा चानुगतोधवल्लभानां वनमात्तमृगं विषन्नवृक्षं समतीतो यमुना तडीमयासिः नियमाय निमञ्जवारिणि त्वम् अभिवीक्षाधर देवि गान्धिनेया विवशो जनि किं निधं विभोस्ते ननु चित्तं त्ववलोकनं समन्दात् पुनरेश निमञ्ज पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अधिकम्बुगदाम्बुजैः स्फुरन्दं सुरसिद्धौ कपरीतमानुलोका सतता परमात्मसौख्यसिन्धौ विनिमत्तप्रणुवन् प्रघारवेद्भिः अविलोक्य पुनश्च कर्षसिन्धो अनुवृत्ता पुलकावृथो ययौ त्वाम् हिमुशीतलीममहाञ्जलेय पुलकोऽसा विदीचोदितेन तेन अधिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वम् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायणाखिलगुरो भगवन्नमस्ते सम्प्राप्तो मधुरां दिनार्धविघमे तत्रान्तरस्मिन् वसन् आरामे विहिदाशनसहितनैः यादपुरी वीक्षितं प्रापो राजपथं चिरं सुधिधृतव्यालोककौरूकल स्त्रीपुंसोऽध्यतगण्यपुण्यनिकलैः आग्रश्यमाणो नु किम् त्वत्पादुरिवद सदागसुभगाः उन्मूर्तिवद्योक्षित सम्प्राप्ता विलसल् पयोदररुजो लोलाभवदृष्टिवद् हारिण्यास्त्व दुरस्थलवदैधे मन्दस्मिधं प्रौढिवत् नैर्मल्योल्लसिथा कजौ गरुचिवद् राजकलावासिता तासामागलयन्नपाङ्गबलनैः मोदं प्रहर्षादुभूतव्यालोलेषु जनेषु तत्र रजकं कञ्जिल्पडिं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीरि तेनोदिताः सद्यस्तस्य करेण शीर्षमहृदाः सोऽव्यापुण्यं गतिं भूयो वाय कमेकमाय कमतिं तोषेण वेषोचितं दांशं स्वं स्वपदं निनेद सुहृदम् को वेदजीवात्मना मालाभिस्तवकैस्तवैरभिपुनर्माला कृता मानितो भक्तिं देन व्रतां दिदेशितपरां लक्ष्मीजलक्ष्मीपदे कुब्जाम् अब्जविलोचनां पदि पुनर्ग्रन्थाङ्गरागेतया दत्ते साधुकिलाङ्गरागमददाः तस्या महान्तं हृदि चित्तस्ता मृदुता मदप्रदहितं गात्रेऽपि तस्या स्फुटं विघ्नन्मञ्जुकरेण तामघनयः तावज्जगत्सुन्दरीं तावन्नश्चिदवैभवास्तविभो नात्यन्धपाभाजनाः यत्किञ्चिद्दधते स्म शक्त्यानुगुणं ताम्बूलमाल्यादिकं गृह्णानाकुसुमादि किञ्चन तथा मार्गे निबन्धाञ्जलिः आदिष्टं वदकाय दोज्य विपुलाम् आस्तीव्रधामी प्रभो
येषामीति विमुक्तया विभगवन् आलेपदात्यातया दूराकादरया रीक्षतगतिः त्वं राविशो गोपुरम् आघोषानुमिदत्वगमः हर्षोल्ललल् देवगी वक्षोजल प्रगलदल्पयोरसविषात् कुकीर्तिरन्धर्गदा आविष्टो नगरीं महोत्सववदिं कोदण्डशालाव्रजन् माधुर्येण नो तेजसानुपुरुषैः दूरेण दत्तान्धराः सङ्गीर्घोषितवर्चितं वरदनोर्मामेरिवादात्पुरः प्राहिण्डासमरोभयगिल समा क्षीरवाङ्क्षीरवी शुक्कं सक्षपणोत्सवस्य पुरतः प्रारम्भभूयोपमाः चाबध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्जय कंसस्याविजवेबुरु स्तदुदिदः कोदण्डगण्डध्वयि चण्डाव्याहतरक्षिपुरे पुरुषरवैः उत्पूरितो भूदुत्वयाम् शिष्टैः दुष्टजनैश्च दृष्टमहिमा प्रीजाजबीजा तथा सम्पश्चन्मुदसम्पदं प्रविजरन् सायं गधो वाणिकां श्रीदाम्ना सकजादिका विरगजं खेदं वदन् प्रस्वपन् आनन्दन्नवदाय कार्यगणनात् आदेश संरक्ष माम् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायणो भगवन्नमस्ते ंसे सौधादिरूढे त्वमपि सकबलः सारु गच्छारुवेषु जङ्गद्वारं गतो उपकुपितकुबलया पीडनाभावलीडम् आविष्टो वेहि मार्गा कुटविधिवदसा निष्ठूरकुद्धबुद्धेहि अम्बष्टस्य प्रणोदा अधिगजुषा भुजुषा हस्तिना गृह्यमाण कीलीमुक्तोदगोवी कुजगलशिरस्पर्धिनं कुम्भवस्य व्याहत्या नीयदास्तं शरणमुवि पुनर्गतो वैभुगासि हस्तप्राप्यो प्रगम्यो धडिति पुनजनस्येदधावान् गजेन्द्रम् क्रीडन्नापाप्यभूमौ पुनरविपदः अस्य दन्तं सजीवं मूला दुन्मूलतन्मूलगमहितमहामौक्तिकायात्ममित्रे प्रादास्त्वं भारमे वीदलितविरजितं राधिकायै दिशेदि रत्नानं दन्तमांसे युतमदहलिना रङ्गवङ्गाविशन्दं त्वं माङ्गल्याङ्गवै अङ्गीरवसकृतमनो रोजनाभिक्षलोकाः हं हं धन्यो हि नन्दो नहि नहि पशुपालङ्कनायो यशोदा नो नो धन्ये क्षणास्मा विलगदिमयमे वेदि सर्वेश हंसुः पूर्णं ब्रह्मैव साक्षात् निरपरिवरमानन्दवन्द्रप्रकाशं यो मे शुक्कं विलासि न खलु बहुजने तावदा विदोमुः दृष्टादत्वं तदेधं प्रथममुपपदे पुण्यकाले च नौका पूर्णानन्दाविभावा सरससमिजुभूतृधानि स्मृतानि प्राणोरो मल्लवीर तदनुद्रवगिरा मुष्टिगो मुष्टिशाली त्वं रामं चाविपेदे धडदडितविधो मुष्टिपादादिरुक्षम् उत्पादापादनाकर्षणविधिधरणानासधां तत्र चित्रं मृत्यो प्रागेव मल्लभ्रुगुरगमदयं भूरिशो बन्धमुक्षान् आदिकष्टं कुमारो सुललितवपुषा मल्लवीरो कडोरो न द्रक्ष्यामो व्रजामं तुलितविरिजने पाशमाणे तधानीं चाणूरं तं करोद्ब्राह्मणविघलत् विघलदसुम्भ्रा बोधयामासितोऽव्यां इष्टो भूमिष्टगोपी उदमदहलिना नष्टशिष्टे ददामि कंसं संवार्य दूरं घलमदिरविदन् कार्यमायां त्यजस्तान् आहन्दं व्याप्तमूर्ते वदनसमशिशल् दूरवंसारणाय दृष्टा दुष्टोदिविस्तं गरुणैव गिरिं मञ्जमञ्जन्नुदञ्जन् दण्डव्यावैश्वं गृहमविदढडान् प्राग्रहीरुग्रसेनिं सद्यो निष्पिष्टसन्धिं भुवि नरपरिमा पाद्यतस्योपरिष्टा ्यापादे तदैव कुलुपरिमदिधा आगिनां पुष्पवृष्टिः
किं किं भूमदस्थधानि सदरममिया दुर्गदा पासवेदे सायोज्यं दुर्गलोका परमवरमियं वासनापालनेमे तत्प्रादिनष्टपिष्टा बुधमदविदरौ सन्नमन्नुग्रसेनं वाराजानमुच्चै विदुकुलमखिलं मुदयन् कामदानि भक्तानामुत्तमं च अवममरगुरो आप्तनीधिं सखायं नन्दारुष्टो नगत्या भवनपुरपदे हिन्दि मे सर्वरोवन् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायणाविलग्नो भगवन्नमस्ते। श्री कृष्ण गोविंद हरे मुरारे श्रीनाथ नारायण वासुदेव श्री कृष्ण गोविंद हरे मुरारे श्रीनाथ नारायण वासुदेव श्री कृष्ण गोविंद हरे मुरारे श्रीनाथ नारायण वासुदेव सर्वत्र गोविंद नाम संकीर्तनम् गोविंद गोविंद मोक्षाब्दि सारमय भागवदाख्य दग्नो नारायणीय नवनीत महो गृहीत्वा मायामयौग परितप्त जनाय योदाद नारायणावनि सुराय नमोस्तु तस्मै गंगा गीता च गायत्री बीज तुलसिका गोपिका चंदनम तत सालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः ये दान्यष्टाप्ययत्नान्यैकलिसमये तुल्प्रसाद प्रवृद्ध्या क्षिप्रम् मुक्ति प्रदानीत्यभिददुर्षयः तेषु मां सज्जयेदा पीताम्बरम् करविराजित शङ्खचक्र कौमोदकी सरसिजम् करुणा समुद्रम् राधा सहायमति सुन्दर मन्दहासम् वातालयेश मनिशं हृदि भावयामि व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्म निधये वासिष्ठाय नमो नमः। यं प्रव्रजन्दमनुपेदमपेदकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेदि तन्मयतया तरवो विनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि नारायणं नमस्कृत्य नरं चैव नरोत्तमम्
देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ओम श्री कृष्णाय परब्रह्मणे नमः। ओम नमो भगवते वासुदेवाय। पटंदो नामानि प्रमद भर सिंधौ निपतिता स्मरंदो रूपं ते वरद कदयंदो गुणकदा चरंदो ये भक्ता त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरण सेवा रस भरेपि अनासक्तं चित्तं भवति भद विष्णो कुरु दयां बवल्पादं भोजस्मरण रसिगो नाम निवहान् अहं गायं गायं कुहजन विवल्स्यामि विजने कृपाते जादा चेत् किमिव नहि लभ्यं तनुमृदां मदीयक्लेशोगप्रशमनदशानाम कियदि न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिता बवल्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगदि खलु गूढात्मगदयो बवल्पादाम्बोजस्मरणविरुजो नारदमुगा चरन्दीशस्वैरं सदद परिनिर्बाद परचित् सदानन्दाद्वैत प्रसर परिमग्नाः किमपरम् बवल्भक्ति स्फीदा भवतु मम सैव प्रशमयेद् अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचो भवेन्मिथ्या रत्या पुरुषवचनप्रायमखिलम् बवल्भक्तिस्तावत्प्रमुखमधुरा तुल्गुणरसाद् किमप्यारूढा चेद् अखिल परिताप प्रशमनी पुनश्चान्दे स्वान्दे विमल परिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमदः प्रार्थ्यमपरम् विदूय क्लेशान्मे कुरु चरणयुग्मं धृतरसम् बवल्क्षेत्रप्राप्तौ करमभि च ते पूजनविधौ भवन्मूर्त्या लोके नयनम् अध ते पादतुलसी परिग्राणे ग्राणम् श्रवणमभि ते चारुचरिते प्रबोधादिव्यादिप्रसभचलिते मामगहृदि त्वदीयं त्वद्रूपं परमरसचिद्रूपमुदियाद् उदञ्जद्रोमाञ्जो गलित बहुहर्षाश्रुनिवहो यदा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्येहादीशा त्वयि खलु पराञ्जोऽपि सुखिनो बवल्स्नेही सोऽहं सुबहुपरितप्ये च किमिदम् अकीर्तिस्ते मा भूद्
వరద గదభారం ప్రశమయన్ బవల్ భక్తోత్తం సం జడిది కురుమాం కంసదమనా. కిముక్తైర్భూయోభిః తవ హి కరుణాయావదుదియాద్ అహం తావద్దేవ ప్రహిద వివిధార్థ ప్రలభిదః. పురక్లుప్తే పాదే వరద తవ నేష్యామి దివసాన్ యదా శక్తి వ్యక్తం నతి నుతి నిషేవా విరజయన్. పురక్లుప్తే పాదే వరద తవ నేష్యామి దివసాన్ యదా శక్తి వ్యక్తం నతి నుతి నిషేవా విరచయన్. యదా శక్తి వ్యక్తం నతి నుతి నిషేవా విరచయన్. శ్రీ హరయే నమః. నారాయణాఖిల గురో భగవన్ నమస్తే.